ओम नमः शंविकाये अथ उत्तमशैलं पंचमोऽध्यायः देवीयोगसंवादः ओम अस्य श्री उत्तमशैलस्य रुद्रार्षिः महासरस्वती देवता अनुष्टुप्छन्दः भीमा शक्ति ब्राह्मणी बीजं सूर्यतत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तमचरित्रवर्णे योगः ओम गंडाचूड़ायानि शंकमसले चक्रं धनुस्सायकं हस्ताभ्यैर्दधीघनादविलसत् सीताक्षुतुल्यप्रभा गौरीरेण समुद्भवां त्रिजगदा आधारभूता महापूर्वां सरस्वती मन्वते शुभाभिरत्याभिनीं ओम मे ऋषिर्वाच पुरा शुम्भरि शुभाभ्याम् असुराभ्यां सतीपते त्रैलोक्यं यज्ञमागच्छ प्रदामलयाश्रयामकाले वसूयया पद्म अधिकारं तदैतवं कौबेरमलयाम्यं च चक्रादे वरुणस्य च कावेव पर्णन्ति च चक्रलोकन्निकर्मण तयो देवा विनियन्तुता रक्तराजा प्रयासिता हृदाधिकारस्य ताभ्यां सर्वे निराकृता महासुराभ्यां तां देवी संस्मरन्त्य प्रयासिता तयास्माकं करोदन्तो यदा पूर्णताभिधा भवदानाशयिष्यामि तर्षणा परमापदा इति कृत्वा मदिदेवा इमवन्दं नगेश्वरं जग्मुतर्करो देवी विष्णुमायां प्रदुष्टुः देवावोचो नमो देवी महादेवी शिवाये सततं नमः नमः प्रकृते भद्राये यदा प्रणतास्मदां रौद्रायै नमो नित्यायै गौर्यै नमो नमः ज्योत्स्नायै चिरंतनरूपिणे सुखायै सततं नमः कल्याणे प्रणतां वृद्धे श्रीये गोर्मे नमो नमः नैवेद्ये गोप्रदां लक्ष्मी सर्वाण्यै नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये गात्रे तदैव कृष्णायै दोम्रायै सततं नमः अतिसौम्यातिरौद्रायै नगातस्यै नमो नमः नमो जगत्प्रतिष्ठायै निर्वेत्रत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येन नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्रे भूतानामधिदेषु या भूतेषु सततं तस्यै याप्यै देवी नमो नमः चिदिरूपेण या कृष्णं तेजव्याप्यस्ति जगत् नमस्तस्यै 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 नमो नमः सुधासुरै पूर्वमपि संशया तदा सुरेन्द्रेण दिनेषु सेविता करोतु सानः शुभेदुरीश्वरी शुभानि वज्राणि बन्धुचापदा या साग्रतं चोचददैत्यदाभिदै अस्माभिः शान्तसुरैर्नमस्यते या तस्मृहाभ्यन्तरमेव मन्दिना सर्वापदो भक्तिविनं प्रणोति ऋषिर्वाचाम् एवं प्रभावियुक्तानां देवानां तत्रपादति स्नातुमभ्याययो गोहि ज्ञानव्यानवनन्दना साम्यवेदांशुरांशुभ्यो भवद्भिष्टो यदेतः शरीरकोशनश्चास्य समुद्भूता प्रतीचिवा तोत्रममैरक्रियते शुम्भदैत्यनिरान्तरे देवै समेतै समरे विशुम्भेन पराजितै शरीरकोशान्तस्य पार्वत्यानि सकाम्बिका कौशिकीनिषु ततो लोकेषु गीयते तस्यां विनिर्ततायां तु कृष्णपूर्सापि पार्वती कालिकेति समागतः हिमाचलराश्रया ततोऽम्बिकापरं योगं विभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च मृत्यो शुम्भनिशुम्भयो ताभ्यां शुम्भाय ताभ्याः सा देवस्तु मनोहरा काव्यास्ते श्रीमहाराजा वासयन्ति हिमाचलं नैव तादृक्कुधिद्रूपं दृष्टं चेन विदुत्तमं न्यायदाम्भाप्यसौ देवी गृह्यतां च सुरेश्वरा त्रिरत्नमणिजा भङ्गी योजयन्ति दिशस्तिषा सानुतिष्ठति दैवेन्द्र तां भवान् द्रष्टुमर्हसि यानि रत्नानि मणयो गजाचारीणि वै प्रभो त्रैलोक्येषु समस्तानि साम्प्रदम्भाति ते कृते अय्यापदसमानीतो यजरत्नं पुरन्दरा पारिजातरत्नच्छायं तदेकोच्चै प्रवाहया विमानं हंससंयुक्तं एतत्तिष्ठति वेङ्कटे रत्नभूतमिहानीतं यदा शीघ्रेतसौभुतं निधिरेशमहापद्मा समानीतो धनेश्वरा इन्द्रकिनीन्द्रलोचापि मालामन्त्राणपङ्कजां चन्द्रं देवारुणं गेहे काञ्चनश्रावितिष्ठति तदायं शन्तनवरो यः पुरास्ति प्रजापते मृत्योरुद्रान्तिका नाम सतीशत्वया पाशस्थलितराजस्य प्रादुस्तवपरिणमे निशुम्भस्याभिजाता समस्तारत्नजातया वह्निजापितदोभ्यं अग्निशौचेन वाससि एवं दैत्येन्द्ररत्नानि समस्तानां कृतानि मे श्रीरत्नमेषा कल्याणी त्वया कस्मान्न कृत्यते ऋषिर्वाचां विषमेहि वनशुम्भ सकदा चण्डमुण्डयो प्रेषयामास सुग्रीवं दुग्धं देव्या महासुरम् इति चेदिरवक्तव्या सा गत्वा वदनं मम यदा चाप्येति सम्प्रीत्या तथा कार्यं त्वया लघु सकत्र गत्वा यथास्ते शरीरोदेशैशोभने सा देवीनां पदप्राह श्रेष्ठमग्रयामिह दूत उवाच देवी दैत्येश्वर शुम्भ
त्रैलोक्ये परमेश्वर दूतोऽहं प्रेषितस्तेन स्वसकाशमिहागता अव्यापदात् सर्वासु यस्सदा देवयोनिषु निर्जिताखिलदैत्यादि संयताकस्मृणुष्वत मम त्रैलोक्यमखिलं मम देवावशानुगा यज्ञभागानकं सर्वान् उपासनामि पृथक् पृथक् त्रैलोक्यवररत्नानि मम वश्यानि शेषदा तथैव गजरत्नं च हृदं देवेन्द्रवाहनं क्षीरोदमदनोद्भूतम् अश्वरत्नं महामये उच्चैः प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रणेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सात्वमस्मानुभागरस यतो रत्नभुजो वयं मावामानुजं पाहि निशुम्भविक्रमं पदत्वं सञ्चलापाहि रत्नभूतासि वैद्यता परमैश्वर्यमतुलं प्राप्तसेवत्वरिग्रहा एतद्बुद्ध्या समालोच्य मत्परिग्रहतां प्रजा ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगो दुर्गा भगवती भद्रा येदं कार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् प्रयोजया त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापि कादृशा किन्तत्रयप्रतिज्ञातं मिथ्याक्रियदेवतं श्रूयतामत्वबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं विभोपति यो मे प्रतिफलो लोके समे कर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरा मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयि वक्त्रं देवी द्रौहि महाव्रता त्रैलोक्ये पुमान् तिष्ठे अग्रे शुम्भनिशुम्भयो अन्येषामनिदैत्यानां सर्वे देवान् वैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः त्रित्वमेका इन्द्राद्या सकला देवा तस्सुर्येषां न संयुगे शुम्भादीनां पदं तेषां श्रीप्रयासति सम्मुखं साधं गच्छमये भोगा पाशं शुम्भनिशुम्भयो तेषा दर्शननिर्भोगा गौरवामागमिष्यसि देव्युवाच एवमेतत्तदी शुम्भो निशुम्भचारि वीर्यवान् किं करोमि प्रतिज्ञामि यदनालोकिता पुरा सर्वं गच्छमये भोगं यदेतत् सर्वमाहुता तदा चक्षुरेन्द्राय सचयुक्तं करोतु यत् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देवी गुणसंवादो नाम पञ्चमोऽध्यायः सर्वत्र देवी नाम संकीर्तनं श्रीमहादेवी नमः।